सिद्धेभ्यः ओम नमः सिद्धेभ्यः ओम नमः सिद्धेभ्यः श्री वीतरागाय नमः। ओम नमो हरते भगवते श्रीमते पार्श्वते धंकराय द्वादश गण परिवेष्टिताय सकुल ध्यानाय पवित्राय सर्वाज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमहि व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय अनंत वीर्याय त्रिलोक वसंकराय सत्य ज्ञानाय सत्य ब्राह्मण दंडन फणामंडलिताय श्रावक श्राविकाय वेगाय प्रमुख चतुर्सर्ग विनाशनाय घाती कर्म विनाशनाय अघाती कर्म विनाशनाय अपयामां छिन्न छिन्दे विन्दे विन्दे रतिकामां छिन्न छिन्दे विन्दे विन्दे रतिकामां सर्वोत्सर्गां सर्वविघ्नां सर्वभयां सर्वराजभयां सर्वअग्निभयां सर्वशत्रुभयां सर्वचोरभयां सर्वदुष्टभयां सर्वरंगभयां सर्वचक्रभयां सर्वमन्त्रां सर्वशूलरोगां सर्वक्षयरोगां सर्वकुष्ठरोगां सर्वरोगां सर्वनरमारे सर्वगच्छ मारे सर्वाश मारे सर्वगो मारे सर्वहिस मारे सर्वधान्य मारे सर्ववृक्ष मारे सर्वगुल मारे सर्वपत्र मारे सर्वपुष्प मारे सर्वफल मारे सर्वराष्ट्र मारे सर्वदेश मारे सर्वविश्व मारे सर्वेताल सर्वनिभयं छिन्न विंद विंद सर्ववेदनिया सर्वमोहिनिया सर्वकष्टिका छिन्न विंद विंद। ओम सुदर्शन महाराज मम चक्र विक्रम तेजो वल सूर्य वीर सांदेन कुरु कुरु सर्वे जनानंदना सर्वभव्यानंदना सर्व गोकुलानंदना सर्व ग्राम नगर खेत करवट मंडप पतन दोरणमुख सवानंदना सर्व लोकानंदना सर्व देशानंदना सर्व यजमानंदना सर्व दुखानंद पच पच कुट कुट शीघ्रम शीघ्रम युत्सकं त्रिलोकेशो व्याधि वसनि वर्जिताम् अभयामं क्षेमिवारोगां स्वस्तिरस्तु विधेयते। सेवमस्तु कुल गोधन धान्य सदास्तु चंद्र प्रभास पूज्य मल्ली वर्धमान पुष्पदंत शीतलनाथ मुनिशुव्रतनाथ नेमिनाथ पार्श्वनाथेभ्यो नमो नमः। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यं रोगिमस्तु सर्वे पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुल गोधन धान्य सदास्तु। श्री।